अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य दिल्ल्यां जैन सत्पुरुषस्य आचार्यस्य विद्यानन्द महाराज इत्येतस्य जन्मशताब्दी समारोहस्य कुर्यात् उद्घाटनम्। देशे वर्षपर्यन्तं समायोजयिष्यते समारोहः। बिहार राज्ये आगामि विधानसभा निर्वाचनमालक्ष्य आयोगेन समारब्धं मतदातृ सूचि पुनरीक्षणाभियानम्। प्रकरणे प्रवर्तमाना राजनीतिः। गृहमन्त्री अमित शाहः गुजरात यात्रायामस्ति। तत्र असौ नैकासां विकासपरियोजनानां करिष्यति उद्घाटनं शिलान्यासं च। ट्रम्प इत्येषः केनडा देशेन समम् अवरोधितवान् वाणिज्यवार्ताम्। उक्तवान् संयुक्तराज्यामेरिकीय प्रविधिपरेषु समवायेषु नववाणिज्यकरप्रवर्तनं साक्षाताक्रमणम्। आगामि सप्ताहे वाणिज्यकरप्रवर्तनपरा घोषणा। क्रीडावार्तायां भारतीयः प्रख्यातः चतुरङ्गक्रीडकः आर् प्रज्ञानन्दः उज्बेकिस्तान मास्टर्स प्रतियोगितायां तत्र समर्जितवान् जयम्। वैश्विकमानाङ्के चतुर्थ क्रीडकः संवृत्तः असौ। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 11 वादने नवदिल्लीस्थिते विज्ञानभवने आयोज्यमानस्य आचार्य विद्यानन्द महाराज वर्यस्य शताब्दी समारोहस्य उद्घाटनं कुर्यात्। अत्रावसरे असौ उपस्थितं जनसमूहमपि सम्बोधयेत्। एषः कार्यक्रमः वर्षपर्यन्तं समायोजयिष्यमाणस्य राष्ट्रिय श्रद्धाञ्जलि समारोहस्य औपचारिकारम्भप्रतीकत्वेन अस्ति। कार्यक्रमस्य उद्देश्यं जैन धर्मस्य आध्यात्मिकगुरोः समाजसुधारकस्य च आचार्य विद्यानन्द महाराजवर्यस्य सन्देशप्रसारणम् अस्ति। वर्षपर्यन्तं समायोजयिष्यमाणे एतस्मिन् समारोहावधौ देशे सांस्कृतिक साहित्यिक शैक्षिक आध्यात्मिकोपक्रमाः उत्थापयिष्यन्ते। अवधेयं यत् आचार्यः विद्यानन्दवर्यः जैन दर्शन नैतिकता विषयेषु 50 पुस्तकानां रचनां कृतवान्। सहैव असौ देशस्य प्राचीन जैनमन्दिराणां जीर्णोद्धार पुनरुद्धार कार्ये अपि महत्त्वपूर्णां भूमिकां निभालितवान्। भारतेन शुक्रवासरे 6,090 सिन्धुजलसन्धेः अन्तर्गतं निर्मितः मध्यस्थन्यायालयः अवैधः घोषितः। सहैव तस्य अधिकारिता अपि सम्पूर्णरूपेण निरस्तीकृता। विदेशमन्त्रालयः जम्मूकश्मीरे किशनगंगा रैटल जलविद्युत् परियोजनासु श्रवणाधिकृतकर्तुः मध्यस्थन्यायालयस्य सप्लिमेण्टल अवार्ड इत्येतमपि निराकृतवान्। मन्त्रालयः इतोपि कथितवान् यत् न्यायालयस्य अस्य सङ्घटनं 6,090 सिन्धुजलसन्धेः उल्लङ्घनं कृत्वा सञ्जातम् आसीत्। केन्द्रीय वित्त वाणिज्यिक विषयक मन्त्रिपदासीना निर्मला सीतारमणवर्या ह्यः नवदिल्ल्यां सार्वजनिकक्षेत्राणां बैंक इत्येतेषां प्रबन्धनिदेशकैः अथ मुख्यकार्यकारी अधिकारिभिः सह वार्षिकस्य समीक्षोपवेशनस्य अध्यक्षतां कृतवती। एतस्मिन् समीक्षोपवेशने वित्तगत प्रबलतायां समावेशि ऋणे ग्राहक केन्द्रित नवाचारे च ध्यानं केन्द्रितम् आसीत्। नवदिल्ल्याः विज्ञानभवने सूक्ष्मलघुमध्यमोद्यम मन्त्रालयद्वारा अन्ताराष्ट्रिय सूक्ष्मलघुमध्यमोद्यम दिवसे कार्यक्रमः आयोजितः गतः। कार्यक्रमे एतस्मिन् राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या मुख्यातिथित्वेन सम्मिलिता अभवत्। कार्यक्रमावधौ राष्ट्रपतिः MSME इत्येतस्मिन् क्षेत्रे महिलानां योगदानं प्रशंसितवती। अथ उक्तवती यत् महिलानां सक्रियसहभागितया एव विकसितभारतस्य लक्ष्यं प्राप्तुं शक्यते। पूरे देश में MSME का फैलाव और करोड़ों लोगों का रोजगार के लिए इस क्षेत्र से जुड़ाव इसे सस्टेनेबल ग्रोथ में महत्वपूर्ण बनाता है। इस क्षेत्र का विकास महिलाओं और कमजोर वर्गों के लोगों को आत्मनिर्भर बनाने में अहम है। ये प्रसन्नता की बात है कि MSME सेक्टर में
हाल के वर्षों में महिलाओं की भागीदारी बढ़ी है। हम सब जानते हैं देश में महिलाएं 50% है। जो महिलाओं का रोजगार बढ़ेगा तो देश का जो हम लोगों का सपना 2047 तक देश को विकसित भारत बनाने का मुझे लगता है वो तब संभव हो सकेगा। उपराष्ट्रपतिः जगदीप धनखडवर्यः उत्तराखण्डराज्यस्य नैनीतालनगरे शेरवुड् महाविद्यालयस्य 55-अधिकैकशततमस्य स्थापनासमारोहस्य अध्यक्षतां कृतवान्। असौ शेरवुड् महाविद्यालयस्य छात्रान् संकायसदस्यान् सम्बोधितवान्। उपराष्ट्रपतिः प्राविधिकसम्पर्कसौविध्यानि अद्भुतानि उक्तवान् इति। Through times where a landline was absolutely a privilege, and look at now, India boasts in the world of having largest number of smartphones, digital penetration and connectivity which is unrivaled in the world. You must have heard very frequently artificial intelligence, Internet of Things, blockchain, machine learning and the kind. But these have entered your life. In school, in workplace, in homes. You will have to change and adapt so that you become worthy citizens of a nation, Bharat, that is home to 1/6 of humanity. निर्वाचनायोगः बिहारराज्ये आगामि विधानसभा निर्वाचनम् आलक्ष्य मतदातृसूची पुनरीक्षणाभियानं समारब्धवान्। तावत् मतदातृसूच्याः विशिष्टं गहन पुनरीक्षणाभियानं शुक्रवासरे पटना समाहरणालये आयोजितं गतम्। इदम् अभियानं निर्वाचनायोगस्य निर्देशानुसारं जुलै मासस्य प्रथमं दिनाङ्कं यावत् सञ्चालयिष्यते। नेपाल देशस्य राजधान्यां काठमाण्डु नगरे 9दशं विश्वसंस्कृतसम्मेलनं प्रवर्तमानमस्ति। 5 दिवसीयस्य एतस्य विश्वसंस्कृतसम्मेलनस्य वैशिष्ट्यविषये केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिना सह संवादं साधितवान् अस्माकं वार्ताहरः डॉक्टर नारायणदत्तमिश्रः। अवलोकयन्तु साधितं संवादांशम् एतम्। 19 विश्वसंस्कृतसम्मेलनस्य अनुषंगेण अद्य तावत् अस्मत्समक्षं राजते केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिः श्रीनिवासवर्खेटिवर्यः, यः स्वयं वस्तुतः आयोजकेषु अन्यतमः एतस्य विश्वसंस्कृतसम्मेलनस्य। महोदय, अहं ज्ञातुकामः यत् वस्तुतः केन्द्रीयसंस्कृतविश्वविद्यालयेन यत् आयोजनम् अत्र विधीयमानं तत्र नाम अनेकानि विशिष्टानि अपि सत्राणि अपि भवेयुः। 5 दिवसीयः वस्तुतः एषः कार्यक्रमः। तर्हि ज्ञातुकामः यत् अत्र किम् अतिविशिष्टं नाम सत्रम्? केन्द्रीय संस्कृत विश्वविद्यालयः प्रतिवर्षम् अन्ताराष्ट्रीयमञ्चे शास्त्रार्थविचारान् प्रस्तावयितुम् एकां गोष्ठीम् आरचयति। अस्मिन् वर्षे विशेषतः महिलाशास्त्रार्थगोष्ठी अस्माभिः समायोजिता। प्रथमवारं प्रायशः अन्ताराष्ट्रीयमञ्चे बालिकाः महिलाश्च शास्त्रार्थान् प्रस्तुवन्ति। पूर्वम् एतद्विषये विचारः आसीत्। भारतदेशे संस्कृताध्ययनक्षेत्रे महिलानां योगदानं किमिति अन्ताराष्ट्रीयमञ्चे ज्ञानं नासीत्। एतन्मुखेन प्रायशः प्रथमवारं महिलावाक्यार्थगोष्ठीद्वारा अन्ताराष्ट्रीयविद्वांसः अवगच्छन्ति भारते महिलाध्ययनं कथं वर्तते इति। अतः तत्र भारतात् कति नाम विशिष्टाः नाम जनाः संस्कृतकार्यक्रमे नाम सहभागित्वेन अत्र आगच्छन्ति? वस्तुतस्तु स्वेच्छया स्वयमेव जनाः अत्र अस्मिन् अन्ताराष्ट्रीयसम्मेलने भागं गृहीतुम् आगताः। तथापि भारतसर्वकारस्य प्रतिनिधिरूपेणापि केन्द्रसर्वकारस्य प्रतिनिधिरूपेणापि बहवः संस्कृतक्षेत्रस्य विशिष्टाः विद्वांसः केचन विशिष्य संस्कृतविश्वविद्यालयानां कुलपतयः भारतस्य विश्वविद्यालयेषु यत्र यत्र प्रसिद्धाः विभागाः सन्ति, दिल्ली, JNU, मुम्बै विश्वविद्यालयः, हैदराबाद विश्वविद्यालयः, चेन्नै विश्वविद्यालयः, एवं प्रसिद्धानां विश्वविद्यालयानां प्रमुखाः अपि अत्र विराजन्ते। एते सर्वेपि वस्तुतः भारतस्य प्रतिनिधिरूपेण अत्र समागताः सन्ति। केन्द्रीयसंस्कृतविश्वविद्यालयद्वारा एते आहूताः सन्तः 40 विद्वांसः आचार्याः अत्र विराजन्ते। वैदेशिकाः अपि नाम एवं बहवः वैदेशिकाः अपि आगताः।
ते केचन वैदेशिकाः भारतमपि आगत्य विशिष्य भारते केन्द्रीयसंस्कृतविश्वविद्यालयस्य परिसरेष्वपि ते प्रचलिष्यन्ति। एषा अपि योजना अत्र वर्तते सहैव। पुनश्च भारतसर्वकारस्य साहाय्येन अस्मिन् पर्याये चतुश्शताधिकाः नानाविषयकविद्वांसः शोधच्छात्राश्च अस्माभिः सम्मानिताः सन्ति। अयमपि विशेषः। अस्तु, तर्हि एते आसन् तत्र कुलपतिवर्याः। महोदयैः तावत् विज्ञापितं यत् वस्तुतः महिलोत्थानं शास्त्रोत्थानपुरस्सरम् अत्र नाम विश्वसंस्कृतसम्मेलने जायमानमस्ति। अथ अनेके गणमान्याः भारतीयाः वैदेशिकाः अपि अत्र उपस्थिताः सन्ति, यैः नाम अखिले अपि जगति संस्कृतस्य प्रसारः अस्ति, साम्प्रतम् इतोपि स्यात् इति अत्र एते परिभावयन्तः सन्ति। अहं तावत् दृश्याङ्कनकारेण नवीनकुमारेण सह नारायणदत्तमिश्रः, DT न्यूज़ इत्येतदर्थम्। संस्कृतसम्मेलनपरायाः वार्तायाः अनन्तरम् इदानीं वैश्विकवार्ता। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः ट्रम्प् इत्येषः केनडादेशेन समं वाणिज्यवार्ताम् अवरोधितवान्। असौ उक्तवान् यत् संयुक्तराज्यामेरिकीयप्रविधिपरेषु समवायेषु नववाणिज्यकरप्रवर्तनं साक्षात् आक्रमणमस्ति। अतः केनडादेशेन समं वाणिज्यगतसन्धिवार्ता नैव भविष्यति। तावत् आगामि सप्ताहे वाणिज्यकरप्रवर्तनपरा घोषणा निश्चिता अस्ति। क्रीडावार्तायां प्रख्यातः भारतीयः चतुरङ्गक्रीडकः R प्रज्ञानन्दः उज्बेकिस्तान् मास्टर्स् इत्येतस्यां प्रतियोगितायां जयं समर्जितवान्। इत्थमसौ वैश्विकमानाङ्के चतुर्थक्रमिकः क्रीडकः अपि संवृत्तः जातः। प्रियाः वीक्षकाः, संस्कृतसंवलितस्य साप्ताहिकस्य वार्तावलीति कार्यक्रमस्य प्रसारणम् अद्य सायं 5:30 भविष्यति। एतस्यैव कार्यक्रमस्य पुनः प्रसारणं श्वः प्रातः 7:30 भविष्यति। अवध्यम् अवलोकयन्तु। दाददीता विचारयन् संस्कृतं न कस्यापि प्रदेशस्य भाषा, समग्रस्य विश्वस्यैव भाषा इति अधुना वयं पश्यामः। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।